आदित्यहृदयं ध्यानं नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मदारिणी विरञ्चिनारायणशङ्करात्मने ततो युद्धपरिश्रान्तं समरे चिन्तयास्तितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपास्तितं दैवतैश्च समागम्य द्रष्टुमाभाग्यतोरणम् उपागम्या ब्रवीत्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यां सनातनम् येन सर्वानरीन् समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावाहं जपे अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम्, चिन्ताशोकप्रशमनम् आयुर्वर्दनमुत्तमम् रश्मिमन्तं समुत्यन्तं देवासुरनमस्कृतं पूजयस्वाविवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वि रश्मिभावनः एष देवासुरगणान् लोकान् पातिगभीस्तिभिः एष ब्रह्मच्च विष्णुच्च शिवः स्कन्दः प्रजापतिः महेन्द्रोदनदः कालो यमः सोमो या पतिः पितरो वसवः साध्यः श्विनौ मरुतो मनुः वायुर्वह्नि ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः कगः कुशागभस्ति मां सुवर्णसादृशो भानुः इरण्यरेतादिवाकरः हरिदश्वाः सहस्रार्चिः सप्त सप्तिर्मरिचि तिमिरोन्मदनः शम्भुः त्वष्टा मार्तन्दकोंशु हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भो दितेः पुत्रः शङ्कः शिशिरनाशनः ह्योमनादस्तमो वेदि भुग्यजुः सामपारदः गणावृष्टिरपामित्रः विन्द्यवीरिः प्लवङ्गमः हातापि मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महाते जरक्तः सर्वभावोद्भवः नक्षत्रग्रहताराणामदिशो विश्वभावनः तेजसामापि तेजस्वि द्वादशात्मान् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः पतये दिनादिपतये नमः जयाय जय भद्राय हर्यवाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नममुग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्तन्दाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वपक्षाय रौद्राय वपुषे नमः तमोग्नाय हिमग्नाय शत्रुघ्नाय हितात्मने कृतज्ञाय देवाय ज्योतिषां पतये नमः तप्तचामिकरबाय वह्नये विश्वकर्मणे समस्तमोऽपि निज्ञाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष दवस्तिभिः येषप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं ये च फलं चैवाग्निहोत्रिणाम् वेदाच्च क्रतवैश्चव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एषमापत्सु कृत्येषु कान्तरेषु वयेषु च कीर्तयन् पुरुषः कच्छिन्नवशीदति राघवा पूजयस्वै नेकाग्रः देवदेवं जगत्पतिम् एतत् त्रिगुणितं जिप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्यो जदामाच यदागतं एतत् श्रुत्वा महातेजः नष्टशोकोऽभवत्तदा दारायमास सुप्रीतः राघवः प्रेतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं त्रिराचम्य शुचिर्भूत्वा तनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मयुद्धाय समुपागमत् सर्वयत्नेन महतावदे महता वदे तस्य धृतो भवत् अधरविरवद निरीक्ष्य रामम् उदितमानः विदित्वा सुरागनमद्य वचस्वरेति ే శ్రీమద్ రామాయణే ఆండే ఫ్రెండ్స్ నేనేదైనా తప్పుగా పాడితే క్షమించండి ఫ్రెండ్స్ ఓకే ఫ్రెండ్స్ ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ థ్యాంక్ యూ